ॐ श्रीं ह्रीं क्लीं क्लौं गं गणपतये नमः सर्वजनं मे वशमानय स्वाहा ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः शिवशक्त्यैकरूपिणी ॐ नमः श्रिवायवं ॐ ॐ श्रीगुरुभ्यो श्री नमः मगिलचरणु गोपालेय स्वामिने ओं श्रां मं जाम नई ओम दोम दुम ध्रम झम नम शिवाय वेण दत्तात्रेय नम ओं ऐं श्री वेण दत्लक्ष्मीदेव्यई नम ओं ह्रीं रौं ह्रीं रौ विष्णुशक्त नम कमलाचक्रमा नम ओ श्रीमात्रे नम नमः शिवाय नमः शिवाय नमः ॐ नमः शिवाय शिवपञ्चाक्षरी उपनिषत् ॐ सः न सह नव भो सह वेर्यं करवावहै तेजस्विना बधे तमस्थु मा विद्विषवहै ॐ सन्तिश्चिस्ते अकारवकारमकारबिन्दोनादात्मकः ॐ प्रणवः तस्मान्नकारमकारसिकारवकार यकाररूपा नकारो ब्रह्मरूपं मकारो विष्णुरूपम् षकारो रुद्ररूपं वकार ईश्वररूपं यकारसदा शिवरूपम् पञ्चाक्षरं पञ्च प्रेतरूपं निवृत्यादिपञ्चकलारूपम् पृथिव्यादिपञ्चतत्त्वरूपं गन्धादिपञ्च गुणरूपम् बिन्द्वादिपञ्चपाशरूपं चतुरस्त्रादिपञ्चमुद्रादिरूपम् ब्रह्मादिकारणीश्वर रूपं पंचमकार रूपं साक्षात्मोक्ष पापो अपापो भवति सत्यं वदा धर्मं चरा आभक्ष्याम न कुरुयात आत्महितम गुरुन्नवधे अभक्ताय न प्रकाशये सप्तकोटि महामंत्राणां सारमे तत्ज्ञात्वा प्राजपे ॐ सहनावतु सहनौ भुनक्तु सह वीर्यं तेजस्विनावधेतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तेः ॐ तच्छत् ॐ नमः शिवाय